श्रीगणेशाय नमः। अथ श्री तारा स्तोत्र। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननां भूरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्री कपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरी माश्रये वाचामीश्वरी भक्तिकल्पलतिके सर्वार्थसिद्धिस्वरे गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया सिञ्चत्वमस्मादृशान् खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटि व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयी मूर्धज ग्रन्थिश्रेणि नृमुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुंफट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यतां तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवा जयसङ्गरे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनं मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत् विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात्। अथ तारा कवचम्। ईश्वर उवाच ॐ तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी शक्तयो हस्तौ क्रमादेता
शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी। ॐ स्तम्भिनी श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय। ॐ क्षोभिणी श्रीं श्रीं मम शत्रून् क्षोभय शोभय। ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रून् मोहय मोहय। ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रून् जृम्भय जृम्भय। ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रून् भ्रामय भ्रामय। ॐ रौद्री स्त्रीं स्त्रीं मम शत्रून् संतापय संतापय। ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रून् संहारय संहारय। ॐ तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा। य इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रून्न संशयः। रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम्। अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधि मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वतीम्। अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात्। न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। श्रीतारादेव्यार्पणमस्तु। अथ श्रीतारा स्तोत्रम्। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननां भोरुहे। फुल्लेन्दीवरलोचने त्रिनयने कर्त्रे कपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये। वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धिस्वरे गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे। नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया सिञ्चत्वमस्मादृशान्। खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटि व्याधूतघण्टाङ्किते। सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयी मूर्धज ग्रन्थिश्रेणि नृमुण्डदामललिते भीमे भयं नाशय। मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुंफट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृशः। मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये। त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम्। तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिसाम्यात्मनः संसाराम्बुधिमज्जने पटतनुर्देवेन्द्रमुख्यासुरान्। मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते। मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवा जयसङ्गरे विजयिनो निःशङ्कमङ्के गताः। देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे। तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं।
त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाच राक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनम् मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत् विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात्। अथ तारा कवचम्। ईश्वर उवाच ॐ तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी शक्तयो हस्तौ क्रमादेता शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी ॐ स्तम्भिनी श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय ॐ क्षोभिणी श्रीं श्रीं मम शत्रून् क्षोभय शोभय ॐ मोहिनी श्रीं श्रीं मम शत्रून् मोहय मोहय ॐ जृम्भिणी श्रीं श्रीं मम शत्रून् जृम्भय जृम्भय ॐ भ्रामिनी श्रीं श्रीं मम शत्रून् भ्रामय भ्रामय ॐ रौद्री श्रीं श्रीं मम शत्रून् संतापय संतापय ॐ संहारिणी श्रीं श्रीं मम शत्रून् संहारय संहारय ॐ तारिणीं श्रीं श्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा। य इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रून्न संशयः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम् अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधि मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः। ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। श्रीतारादेव्यार्पणमस्तु। अथ श्रीतारा स्तोत्रम्। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननां भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रे कपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धिस्वरे गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया
सिञ्चत्वमस्मादृशम् खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटी व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयी मूर्धज ग्रन्थिश्रेणि नृमुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुंफट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिसाम्यात्मनः संसाराम्बुधिमज्जने पटतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवा जयसङ्गरे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनम् मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत् विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात् अथ तारा कवचम् ईश्वर उवाच ॐ तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी शक्तयो हस्तौ क्रमादेता शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी ॐ स्तम्भिनी श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय ॐ क्षोभिणी श्रीं श्रीं मम शत्रून् क्षोभय शोभय ॐ मोहिनी श्रीं श्रीं मम शत्रून् मोहय मोहय ॐ जृम्भिणी श्रीं श्रीं मम शत्रून् जृम्भय जृम्भय ॐ भ्रामिनी श्रीं श्रीं मम शत्रून् भ्रामय भ्रामय ॐ रौद्री श्रीं श्रीं मम शत्रून् संतापय संतापय ॐ संहारिणी श्रीं श्रीं मम शत्रून् संहारय संहारय ॐ तारिणीं श्रीं श्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमां धारयेद् विद्यां त्रिसन्ध्यं वापि यः पठेत्
सदुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रून्न संशयः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम् अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधि मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात् श्रीतारादेव्यार्पणमस्तु। अथ श्रीतारा स्तोत्रम्। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननां भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रे कपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धिस्वरे गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया सिञ्चत्वमस्मादृशान् खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटि व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयी मूर्धज ग्रन्थिश्रेणि नृमुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुंफट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिसाम्यात्मनः संसाराम्बुधिमज्जने पटतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवा जयसङ्गरे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनम् मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः
ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत् विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात्। अथ तारा कवचम्। ईश्वर उवाच ॐ तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी शक्तयो हस्तौ क्रमादेता शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी ॐ स्तम्भिनी श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय ॐ क्षोभिणी श्रीं श्रीं मम शत्रून् क्षोभय शोभय ॐ मोहिनी स्त्रीं स्त्रीं मम शत्रून् मोहय मोहय ॐ जृम्भिणी स्त्रीं स्त्रीं मम शत्रून् जृम्भय जृम्भय ॐ भ्रामिनी स्त्रीं स्त्रीं मम शत्रून् भ्रामय भ्रामय ॐ रौद्री स्त्रीं स्त्रीं मम शत्रून् संतापय संतापय ॐ संहारिणी स्त्रीं स्त्रीं मम शत्रून् संहारय संहारय ॐ तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा। य इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रून्न संशयः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम् अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधि मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः। इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्। श्रीतारादेव्यार्पणमस्तु। अथ श्रीतारा स्तोत्रम्। मातर्नीलसरस्वती प्रणमतां सौभाग्यसम्पत्प्रदे प्रत्यालीढपदस्थिते शवहृदि स्मेराननां भोरुहे फुल्लेन्दीवरलोचने त्रिनयने कर्त्रे कपालोत्पले खड्गं चादधति त्वमेव शरणं त्वामीश्वरीमाश्रये वाचामीश्वरि भक्तिकल्पलतिके सर्वार्थसिद्धिस्वरे गद्यप्राकृतपद्यजातरचना सर्वार्थसिद्धिप्रदे नीलेन्दीवरलोचनत्रययुते कारुण्यवारान्निधे सौभाग्यामृतवर्धनेन कृपया सिञ्चत्वमस्मादृशान् खर्वे गर्वसमूहपूरिततनो सर्पादिवेशोज्ज्वले व्याघ्रत्वक्परिवीतसुन्दरकटि व्याधूतघण्टाङ्किते सद्यः कृत्तगलद्रजः परिमिलन् मुण्डद्वयीमूर्धज ग्रन्थिश्रेणि नृमुण्डदामललिते भीमे भयं नाशय मायानङ्गविकाररूपललना बिन्द्वर्धचन्द्राम्बिके हुंफट्कारमयि त्वमेव शरणं मन्त्रात्मिके मादृशः मूर्तिस्ते जननी त्रिधाम घटिता स्थूलातिसूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राज्ञैर्नुतामाश्रये
त्वत्पादाम्बुजसेवया सुकृतिनो गच्छन्ति सायुज्यताम् तस्याः श्रीपरमेश्वरत्रिनयन ब्रह्मादिशाम्यात्मनः संसाराम्बुधिमज्जने पटतनुर्देवेन्द्रमुख्यासुरान् मातस्ते पदसेवने हि विमुखान् किं मन्दधिः सेवते मातस्त्वत्पदपङ्कजद्वयरजो मुद्राङ्ककोटिरिणस्ते देवा जयशङ्करे विजयिनो निःशङ्कमङ्के गताः देवोऽहं भुवने न मे सम इति स्पर्धां वहन्तः परे तत्तुल्यां नियतं यथा शशिरवि नाशं व्रजन्ति स्वयं त्वन्नामस्मरणात् पलायनपरान् द्रष्टुं च शक्ता न ते भूतप्रेतपिशाचराक्षसगणा यक्षश्च नागाधिपाः दैत्यादानवपुङ्गवाश्च खचरा व्याघ्रादिका जन्तवो डाकिन्यः कुपितान्तकश्च मनुजान् मातः क्षणं भूतले लक्ष्मीः सिद्धिगणश्च पादुकमुखः सिद्धास्तथा वैरिणां स्तम्भश्चापि वराङ्गने गजघटा स्तम्भस्तथा मोहनम् मातस्त्वत्पदसेवया खलु नृणां सिद्ध्यन्ति ते गुणाः क्लान्तः कान्तमनोभवोऽत्र भवति क्षुद्रोऽपि वाचस्पतिः ताराष्टकमिदं पुण्यं भक्तिमान् यः पठेन्नरः प्रातर्मध्याह्नकाले च सायाह्ने नियतः शुचिः लभते कवितां विद्यां सर्वशास्त्रार्थविद् भवेत् लक्ष्मीमनस्वरां प्राप्य भुक्त्वा भोगान्यथेप्सितान् कीर्तिं कान्तिं च नैरुज्यं सर्वेषां प्रियतां व्रजेत् विख्यातिं चापि लोकेषु प्राप्यान्ते मोक्षमाप्नुयात् अथ तारा कवचम् ईश्वर उवाच ॐ तारायाः स्तम्भिनी देवी मोहिनी क्षोभिनी तथा हस्तिनी भ्रामिनी रौद्री संहारण्यापि तारिणी शक्तयो हस्तौ क्रमादेता शत्रुपक्षे नियोजिताः धारिता साधकेन्द्रेण सर्वशत्रुनिवारिणी ॐ स्तम्भिनी श्रीं श्रीं मम शत्रून् स्तम्भय स्तम्भय ॐ क्षोभिणी श्रीं श्रीं मम शत्रून् क्षोभय शोभय ॐ मोहिनी श्रीं श्रीं मम शत्रून् मोहय मोहय ॐ जृम्भिणी श्रीं श्रीं मम शत्रून् जृम्भय जृम्भय ॐ भ्रामिनी श्रीं श्रीं मम शत्रून् भ्रामय भ्रामय ॐ रौद्री श्रीं श्रीं मम शत्रून् सन्तापय सन्तापय ॐ संहारिणी श्रीं श्रीं मम शत्रून् संहारय संहारय ॐ तारिणीं श्रीं श्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमां धारयेद्विद्यां त्रिसन्ध्यं वापि यः पठेत् स दुःखं दूरतस्त्यक्त्वा ह्यन्याच्छत्रून्न संशयः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्या प्रत्यङ्गिरा ह्येषा सर्वतो रक्षयेन्नरम् अनया विद्यया रक्षां कृत्वा यस्तु पठेत् सुधि मन्त्राक्षरमपि ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ॐ ह्रीं उग्रतारायै नीलसरस्वत्यै नमः इमं स्तवं धियानो नित्यं धारयेन्नरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात्
श्रीतारादेव्यार्पणमस्तु।